1800 पर्यन्तं संस्कृतस्य भाषायाः क्षेत्रे साहित्यक्षेत्रे सर्वत्र सुवर्णकालः इति। यदा एते बालिकाः लघुछात्राः न जानन्ति, मम तु अत्र सर्वान् उद्दिश्य वक्तव्यम् इति कृत्वा किञ्चित् तथापि वदामि। यदा रसगङ्गाधरः इति एकः ग्रन्थः अस्ति जगन्नाथपण्डितस्य, भवन्तः केवलं शृण्वन्तु। 1800 मध्ये अभवत्। तर्हि 1800 मध्ये तस्य ग्रन्थस्य लेखनानन्तरं पुनः तादृशग्रन्थाः न जाताः, तादृशदृढाः ग्रन्थाः न जाताः। तस्य कारणम् एतदस्ति, 1800तः अग्रे 1800तः अग्रे यत् वैदेशिक आक्रमणानि एतत् सर्वं भूत्वा तावत्पर्यन्तं समाजस्य सामान्यस्तरे या भाषा आसीत् सा भाषा पुनः अग्रे अग्रे गत्वा व्यवहारपदात् नष्टा जाता। तर्हि कापि भाषा यदि व्यवहारे नास्ति, व्यवहारात् निर्गच्छति, तर्हि सा भाषा पुनः अन्येषां पुरतः सा भाषा किञ्चित् क्लिष्टा इव भासते। कारण व्यवहारे नास्ति, व्यवहारात् बहिर्गतः, तस्यां भाषायां रचना नास्ति, लेखनं नास्ति, अथवा लेखनम् अस्ति चेदपि यदि प्रौढमात्रं भवति चेत् सा भाषा पुनः क्लिष्टा इति एक किं वदामः स्टाम्पिङ्ग् भवति। एषा भाषा क्लिष्टा इति। संस्कृतस्य सा स्थितिः जाता। वस्तुतः भाषायाः प्रयोगाभावेन भाषा कठिना इति एक भावना समाजे निर्मिता। भवन्तः जानन्ति, भाषायाः पठने 4 सोपानानि भवन्ति। एकभाषापठने 4 सोपानानि भवन्ति। अहं ह्यः उद्घाटनसत्रेपि भवतां पुरतः एतत् उक्तवान्। कारणं तत्र मुख्यः अंशः भाषायाः पठने श्रवणम् इति अंशः भवति। श्रवणेन विना भाषा न भवति। कारणम् इन्पुट् भवति चेदेव औट्पुट् भवति। यदि इन्पुट् नास्ति, औट्पुट् नास्ति। तर्हि श्रवणम् अनन्तरं भाषणम् इति भाषायाः एकः भागः। पठनं लेखनम् इति द्वितीयः भागः। सो दैट इज हायर स्टेज। प्राथमिकभागः इत्युक्ते श्रवणं। यदा उदाहरणं वयं भवन्तः गृहेषु शिशवः कथं भाषां पठन्ति? शृण्वन्ति वदन्ति, शृण्वन्ति वदन्ति, इमिटेट् कुर्वन्ति, अनुकरणं कुर्वन्ति। यदि अनुकरणं कर्तुं किमपि नास्ति इति चिन्तयतु, तर्हि किं भवति? वक्तुं प्रकाशनार्थं किमपि न भवति। यदि शृण्वन्ति चेदेव प्रकाशने भवन्ति, यदि न शृण्वन्ति तर्हि प्रकाशनं न भवति। एषा महती समस्या अस्ति। यदि तत् सः भागः लुप्तः भवति, अनन्तरं पुनः टेक्स्चुवल् ग्रान्थिकी भाषा इति कथयति। ग्रन्थे भवति पठनं लेखनम्, अन्यदेकं तु मुखे भवति, अपरं तु पुस्तके भवति। एकं तु मुखे भवति, अपरं तु पुस्तके भवति। तर्हि मुखेन यत् प्रथमं यत् वयम् उच्चारणं कुर्मः तद् अत्यन्तं सरलं भवति। इदानीम् अत्र तमिळ् भाषीयाः भवन्तः, भवत्सु एकोऽपि न कथयति तमिळ् भाषा कठिनभाषा इति। परन्तु कश्चन हिन्दीप्रदेशात् कोऽपि आगच्छति अत्र, भवतां भाषां श्रुत्वा किं कथयेयुः? तमिळ् भाषा अत्यन्तकठिना भाषा इति कथयेयुः। मलयाळभाषापि एवमेव। मां सर्वदा, अहम् उत्तरभारते एव अधिककालं जीवितवान्, तर्हि मां सर्वदा उत्तरभारतीयाः कथयन्ति, भवतः मलयाळभाषा इति बहु कष्टं, कठिनमेव कठिनमिति। परन्तु अस्माकं गृहेषु एकवर्षादारभ्य मलयाळभाषा एव वार्तालापं कुर्वन्ति। यदा भवतामत्र एकवर्षः शिशवः तमिळ् भाषा एव वार्तालापं कुर्वन्ति। तेषु कोऽपि एतावत्पर्यन्तम् अद्यपर्यन्तं कोऽपि शिशुः मातृभाषा अध्ययनकाले एषा भाषा कठिना इति केनापि न उक्तम्। अहं तु न श्रुतवान्। तस्य कारणमेतदस्ति,
निरन्तरं श्रवणम् अनन्तरं निरन्तरं तस्य भाषणम् इति अस्ति भाषायाः तदेकं सरलं मुखं भवति। यदि एका भाषा तां भाषां वयं न जानीमः तस्याः भाषायाः विषये अस्माकं व्यवहारसामर्थ्यं नास्ति तर्हि इदानीम् उदाहरणाय भवन्तः काचित् चैनीस् भाषां स्वीकरोतु भवतु कोऽपि चैनीस् भाषां न जानाति तर्हि अहमत्र आगत्य उपविश्य चैनीस् भाषायाः व्याकरणं पाठयामि इति चिन्तयतु का कथा भवेत् भवतः एतत्तु सर्वे निद्रां कुर्युः अन्यथा एतद् हाल् त्यक्त्वा धावेयुः कारणं भवतां जीवने कदापि तां भाषां भवन्तः न श्रुतवन्तः न उक्तवन्तः तस्य ABCD भवन्तः न जानन्ति अनन्तरं कश्चन आगत्य उपविश्य व्याकरणं पाठयति भवन्तः किं कथयेयुः एषा भाषा कठिना भाषा इति कथयेयुः कालान्तरे संस्कृतस्यापि एषा एव अवस्था जाता अर्थात् ध्वनिप्रधानः भागः इत्युक्ते श्रवणम् अनन्तरं भाषणम् इति भागः ध्वनिप्रधानः भागः अनन्तरम् अपरः भागः अस्ति लिपिप्रधानः भागः लिपिप्रधानः इति रैटिङ्ग् रीडिङ्ग् एण्ड् रैटिङ्ग् तदा लिसनिङ्ग् अनन्तरं स्पीकिङ्ग् इति भागः अस्ति सः ध्वनिप्रधानः भवति अपरः लिपिप्रधानः भवति वस्तुतः भाषायाः अध्ययनस्य सम्प्रदायः 1 2 3 4 इत्युक्ते श्रवणम् अनन्तरं भाषणम् अनन्तरं रीडिङ्ग् अनन्तरं रैटिङ्ग् इति सर्जनात्मकलेखनम् इति अर्थः भवन्तः अन्यथा न चिन्तयन्तु रीडिङ्ग् इत्युक्ते लिपिपठनं लिपिवाचनम् इत्यादिकं देन् आफ्टर् देट् रैटिङ्ग् इति वयं लिखामः यत्किमपि दिस् इस् द मेथड् आफ् लर्निङ्ग् द लाङ्ग्वेज् न्यू लाङ्ग्वेज् LSRW इति वदति एतद् नेचुरल् लाङ्ग्वेज् लर्निङ्ग् प्रोसेस् इति भवति नेचुरल् लाङ्ग्वेज् लर्निङ्ग् प्रोसेस् इत्युक्ते NLLP इति कथ्यते तद् वस्तुतः कस्यापि भाषायाः सिस्टम् तदस्ति परन्तु अस्माकं भाषायाः समस्या या जाता बहुभ्यः गतवर्षेभ्यः एतद् नेचुरल् लाङ्ग्वेज् लर्निङ्ग् प्रोसेस् इति नैसर्गिकं भाषाध्ययनम् इति तत् त्यक्त्वा वयं ट्रान्स्लेशन् मेथड् मध्ये गतवन्तः ट्रान्स्लेशन् मेथड् इत्युक्ते वयं केवलं लिपिप्रधानभागस्य अभ्यासं कुर्मः सो लिपिप्रधानभागस्य अभ्यासं कुर्मः चेत् अस्माकं नित्यजीवने व्यावहारिके एषा भाषा न भवति तेन कारणेन किं भवति इत्युक्ते एकः छात्रः पञ्चमकक्षातः वा अष्टमकक्षातः दशमकक्षापर्यन्तं द्वादशकक्षापर्यन्तं यदि पठन्ति तां भाषां परन्तु तदनन्तरमपि सः तया भाषया स्वस्य भावान् आविष्कर्तुं न शक्नोति यदि पश्यतु 5 वर्षाणि एकः एकां भाषां पठति परन्तु तस्य भावान् तया भाषया आविष्कर्तुं न शक्नोति तर्हि जनाः किं वदेयुः दोषः बालकस्य इति न दोषः भाषायाः इति कथयेयुः कारणं तस्य टीचर् न अङ्गीकरोति एतत् मम दोषः इति छात्रः स्वयं न अङ्गीकरोति तस्य सर्टिफिकेट् मध्ये मार्क् अस्ति संस्कृतम् औट् आफ् 100 99 टीचर् टीचर् तु बहु सम्यक् अस्ति तेन कारणेन बालकः औट् आफ् 100 99 प्राप्तवान् परन्तु वस्तुतः तदेव ड्रामा अस्ति 99 तद् ड्रामा कथं भवति इत्युक्ते तत्र प्राक्टिकल् किमपि न भवति यदा उदाहरणाय भवतां पेपर् मध्ये परीक्षार्थं वाक्यप्रयोगं कुरुतः यूस् इन् सेण्टेन्स् इति भवति यदा तदा अस्माकं सम्भाषणशिबिरेषु शतशः वाक्यानि भवन्ति यदा तदा परन्तु विद्यालये भवन्तः पश्यन्तु 5 सेण्टेन्सस् लिखित्वा यच्छन्ति यदा तदा यदा सूर्यः उदयति तदा पुष्पाणि विकसन्ति इत्यादि 1 2 3 4 5 एतत् क्वश्चन् आगच्छति एतद् आन्सर् तत्र बालकस्य सृजनात्मकता इति कुत्र भवति सो देर् इस् नो जेन्युइन् प्रोडक्शन् आफ् दि सेण्टेन्सस् तत्र केवलं किं भवति पूर्वनिर्धारितवाक्यानि पूर्वनिर्धारितप्रश्नाः
पूर्वनिर्धारितानि उत्तराणि तदेव तत्र कॉपी पेस्ट करोति. सो दिस् कॉपी पेस्टिंग किं करोति इत्युक्ते अग्रे गत्वा स्वयं किमपि कर्तुं न शक्नुवन्ति. एवं भवन्तः चिन्तयन्तु, शतवर्षाणि एतत् मेथड् फोलो भवति इति चिन्तयन्तु. शतवर्षाणां कालखण्डे एतत् मेथड् एवमेव करोति चेत् स्वाभाविकरूपेण भाषा कठिना इति व्यवहारः भवति. कारणं कोऽपि न टीचर् वा न स्टूडेंट वा स्वयं तस्य भाषायां प्रयोगं कर्तुं न प्रभवन्ति, न प्रयासं कुर्वन्ति. तस्य कारणं दोषः इति न, व्यवस्था कारणेन. सद्व्यवस्थातः अग्रे गत्वा उपरि गत्वा चिन्तयितुं जनाः प्रयत्नं न कुर्वन्ति इति कृत्वा केवलम् एकं मुखमेव प्रचारे भवति. एतत् श्रवणाभ्यासः न भवति, भाषणाभ्यासः न भवति. तेन संस्कृतं कठिनम् इति वस्तुतः एक किं वदामः, एक भावः, तत्र भावः इति न, दुर्भावः प्रसृतः भवति. भावः इति वदति सकारात्मकता भवति, दुर्भावः समाजे भवति. वस्तुतः संस्कृतं तथा नास्ति, तथा भाषायां तथा नास्ति. इदानीं पश्यतु, इदानीं वाल्मीकिविषये अत्र प्रतिपादितमस्ति. भवन्तः वाल्मीकिरामायणम् एकवारं पश्यन्तु. तपस्वाध्याय निरतं महर्षि वाग्विदाम्बरं नारदं परिपप्रच्छ वाल्मीकिर्मुनिपुङ्गवः इति अत्यन्तसरलश्लोकाः. कोऽन्वस्मिन् साम्प्रतं लोके गुणवान् कश्च वीर्यवान् धर्मज्ञश्च कृतज्ञश्च कश्चैकप्रियदर्शनः. एषः नारदं प्रति वाल्मीकिः पृच्छति. अत्र अत्यन्तसरलं महाकाव्यं, विश्वकाव्यमस्ति. अत्यन्तं कुत्र कठिनता अस्ति? रामायणम् इति अत्यन्तं सरलं महाकाव्यं. कोऽन्वस्मिन् साम्प्रतं लोके कः अस्ति गुणवान्, कः अस्ति वीर्यवान्, कः अस्ति धैर्यज्ञः, कः अस्ति कृतज्ञः इत्यादि लघु प्रश्नाः भवन्ति. तत्र तस्य उत्तराणि विश्वागोवंशप्रभो रामो नाम इति तत्र वर्णयति उत्तरं. भवन्तः पूर्णं श्लोकं पश्यन्तु, सर्वानपि श्लोकान् पश्यन्तु. अत्यन्तसरलया वाण्या तत्र प्रतिपादयति. तर्हि सरलमुखमस्ति. एकम् उदाहरणं वदामि. भवन्तः ये ज्येष्ठाः किञ्चित् तूष्णीं उपविशन्तु. बालकान् पृच्छामि, कारणम् एतद् भवन्तः कदाचित् एतद् उदाहरणं श्रुतवन्तः. डित्थः कीलालम् अश्नाति इति एकं वाक्यं. भवती तस्य अर्थम् अवगतवती वा न अवगतवती? न. डित्थः कीलालम् अश्नाति ज्ञातवती वा? बहु कठिनमस्ति. पश्यतु, लघुवाक्यमस्ति. अहम् उक्तवान् डित्थः कीलालम् अश्नाति इति उक्तवान्. ये पूर्वं श्रुतवन्तः ते जानन्ति, अन्यथा अहं वदामि 100% जनाः एतस्य अर्थं वक्तुं न शक्नुवन्ति. बालः जलं पिबति. कः अर्थः? सर्वे ज्ञातवन्तः. कस्यापि संशयः अस्ति? बालः जलं पिबति. समानं वाक्यम्. अहं पूर्वम् उक्तवान् डित्थः इत्युक्ते बालः, किलालम् इत्युक्ते जलम्, अश्नाति इत्युक्ते खादति पिबति. उभयोः अर्थयोः मध्ये अश्नाति इति धातुप्रयोगः भवति. तर्हि पश्यतु भवन्तः कथमस्ति. एकमेव भावम् अहं वाक्यद्वयेन अत्र प्रदर्शितवान्. प्रथमं वाक्यं शिरसः उपरि गतं, बाउन्सर् उपरि गतं. द्वितीयं वाक्यं भवन्तः बहु आनन्देन स्वीकृतवन्तः. बहु समीचीनं, जलं पीतं. बालकः पुरतः एव जलं पीतवान् इव दृश्यते. एतदेव भाषायाः सरलमुखम् इति एकमस्ति, अपरं तु कठिनमुखम् इति अपरमस्ति. पश्यतु, वयं महार्घः इति कास्ट्लि इति वदामः. यत् बहु क्लेशेन
बहु क्लेशेन यत् प्राप्नोति तद् लोके दुर्लभम् इति व्यवहारः। अर्थात् क्लेशं विना यत् प्राप्तुं न शक्नुवन्ति तत् दुर्लभम् इति कथयति। दुर्लभः इति कथयितुं महार्घः भवेत् इति न, प्राप्तुं क्लेशः अस्ति चेत् दुर्लभः, तस्य मूल्यम् इति विषयः न। तत् 100 रूप्यकाणि वा भवतु 10 रूप्यकाणि वा भवतु, यदि दुर्लभः अस्ति इति क्लेशः अस्ति प्राप्तुं तर्हि दुर्लभः इति। भाषायामपि एवमेव अस्ति। भाषायाः यदि वयम् अर्थावगमनाय सर्वदा कठिनताम् अनुभवामः तर्हि कठिनमिति भवति। भाषायाः सरलं मुखं वयं पश्यामः तर्हि तत् सरलमिति कथयति। तर्हि एतद् वाक्यं श्रुत्वा सर्वे एवमेव अस्ति वा संस्कृतं, बालः जलं पिबति, अनन्तरं बालः जलं पिबति इति दर्शयति चेत् सर्वे ज्ञातवन्तः, अरे अरे एतत्तु पठितुं सरलमस्ति, कठिनं नास्ति। परन्तु अयं गत्वा दित्थः किलालमश्नाति इति कथयति चेत् जनाः धावयन्ति, अरे एतादृशभाषामास्तु इति कथयति। सो एतत् कालखण्डेन बहुभ्यः कालखण्डेन इदानीं किं भवति, भाषायाः एकम् अपरं मुखं तत् पुरतः आगतं, सरलं मुखं किञ्चित् पृष्ठतः गतं। तेन कारणेन किं वदति, एषा समस्या जाता संस्कृतं। संस्कृतं तथा कठिनं नास्ति, कुत्रापि नास्ति, यथेष्टं कुत्रचित् वयं भाषां पश्यामः चेत् भाषायाः भागद्वयम्, एकं तु सामान्य भाषा, अपरं तु ज्ञानभाषा इति अस्ति। अर्थात् शास्त्राणि, इतिहासः इत्यादिकं लिखितभाषा इति। तत् कदाचित् किञ्चित् भाषा कठिना भवति, क्लिष्टा भवति, तत्तु सर्वभाषासु भवति। तमिळ् भाषायामपि अस्ति, तमिळ् भाषायां सामान्य डैली न्यूस् पेपर् भाषा भिन्ना भवति। भवतः अकनानूरु पुरनानूरु इत्यादीनां भाषा तु भिन्ना भवति, तत् समानं न भवति। तत् भाषा प्रतिदिनव्यवहारस्य भाषा भिन्ना भवति। लेखनस्य विशेषतया शास्त्रस्य ज्ञानस्य तद् लेखनस्य भाषा भिन्ना भवति। परन्तु एतेन प्रवेशं कृत्वा वयं तावत्पर्यन्तं गच्छामः इति अस्ति। इदानीम् अस्माकं किं जातम् इत्युक्ते बहुभ्यः वर्षेभ्यः अस्माकं प्रवेशमार्गः अवरुद्धः। सो प्रवेशमार्गः अवरुद्धः चेत् साक्षात् गन्तुं यः मार्गः भवति तद् गेट् लाक् अस्ति। तर्हि एकस्य गृहस्य प्रवेशनाय भवतः इदानीं किं कुर्वन्ति, भवतः पृष्ठतः धावन्ति, इतः धावन्ति, कदाचित् भवतां भित्तिका भवति तस्य कूर्दनं कर्तुं प्रयत्नं करोति, अन्ततो गत्वा निराशा भवति, तर्हि वदति अरे अत्र प्रवेशः कठिनम्। वस्तुतः राजमार्गः अस्ति गन्तुं, तं राजमार्गं वयं कीलनं कृत्वा स्थापितवन्तः, तत् सः मार्गः सरलभाषा इति। तर्हि भाषायाः अनन्तरं भवन्तः वदन्तु एषा भाषा सरलभाषा इति अहं किमर्थं कथयामि इत्यपि वदन्तु। भाषायाः प्रयोगः आसीत् अस्माकं, संस्कृतभाषायाः प्रयोगः आसीत्, तत्र संशयः नास्ति। प्रयोग भाषा इत्यस्य अर्थः एव भाष्यते अनया इति भाषा। भाषा इत्युक्ते आशयः भाष्यते अनया, टु कम्युनिकेट with articulating sounds. Language is the mode of communication with articulating sounds. यदि कम्युनिकेशन न भवति सा भाषा नास्ति। भाषा इति अर्थः एव न भवति। भाषायाः भाषात्वं व्यवहारे भवति, कम्युनिकेशन मध्ये भवति। तन्नास्ति चेत् संस्कृतभाषा नास्ति। एतत् पाणिनि-पतञ्जलि-कालतः वयं पश्यामः, अस्माकं सर्वत्र व्यावहारिकानि पदानि वयं द्रष्टुं शक्नुमः। जनाः सामान्यव्यवहारेषु येषां पदानां प्रयोगं कृतवन्तः तानि पदानि वयं द्रष्टुं शक्नुमः। अहम् उदाहरणाय वदामि, साहित्यभाषा न, सामान्यव्यवहारभाषा। एकः शब्दः अस्ति संस्कृते, पात्रे समितः। भवन्तः श्रुतवन्तः वा न श्रुतवन्तः? समस्या एषा एव समस्या। कारणं सः एकः सरलः शब्दः प्रयोगाभावेन कठिनः जातः। पात्रे समितः इति अत्यन्तव्यावहारिकी गार्हिकव्यवहारस्य भाषा, गृहव्यवहारस्य। कश्चन बालकः, गृहे युवकः गृहे किमपि कार्यं न करोति,
गृहस्य किमपि कार्यं न पश्यति, इतस्ततः भ्रमणं करोति। यदा भोजनकाले करेक्ट् आगत्य गृहे उपविशति, तादृशस्य नाम अस्ति पात्रे समितः। अत्यन्त यद् काव्यभाषा नास्ति, सामान्यभाषा। यदा सः पात्रे समितः इत्युक्ते गृहस्य कृते कोऽपि लाभः नास्ति, केवलं भोक्तुम् आगच्छति। लौकिकः साधारणः प्रयोगः। तीर्थकाकः, तीर्थकाकः श्रुत्वा किमपि अवगतं न अवगतं। तीर्थकाकः इति केचन भवन्ति। तीर्थकाकः इत्युक्ते केचन एवमस्ति, बहुत्र कुत्रचित् अद्य गत्वा किमपि पठितुं गच्छति, किञ्चित् कालं पठति, तदनन्तरं तत् त्यजति। अद्य गच्छति अहम् इंजिनियरिङ्ग् करोमि इति, इंजिनियरिङ्ग् अर्धं कृत्वा गत्वा इदानीम् अग्रे अहं कामेर्स् करोमि इति गच्छति। तदपि तत्र न कृत्वा इदानीम् अहं किमपि अपरं कर्तुं गच्छति इति किमपि कार्यं सम्यक् पूर्णं न करोति, तर्हि सः तीर्थकाकः। अयं तीर्थकाकः इत्युक्ते सः कमपि विद्यां पूर्णं न करोति इत्यर्थः। व्यावहारिकः शब्दः। एकः शब्दः अस्ति, बहु कामेडि अस्ति, कर्णे टिलुटिरा, संस्कृतशब्दः अस्ति। भवन्तः न चिन्तयन्तु अहमेवमेव कल्पनां करोमि इति। वैयाकरणसिद्धान्तकौमुदी पश्यतु, वैयाकरणसिद्धान्तकौमुद्यां भट्टोजीदीक्षितः एतान् सर्वान् शब्दान् समासप्रकरणे प्रतिपादितानि सन्ति। कर्णे टिलुटिरा इत्युक्ते एवं भवति। इदानीं भवन्तु द्वौ एवं चलति एव, सर्वदा कोऽपि अपरस्य कर्णे किमपि किमपि कथयति इति चिन्तयतु एव उपविश्य। तस्य नाम अस्ति कर्णे टिलुटिरा। कथा स्वयं न शृणोति किमपि, अपरमपि श्रोतुम् अवसरं न ददाति, किमपि काव्यभाषा नास्ति, व्यावहारिकी भाषा, गार्हिकी भाषा, सामान्य व्यवहारस्य भाषा। नष्टा शब्दः प्रयोगेन। यदा यदा पश्यतु, खलेभुसम् इति एकः शब्दः। खलेभुसम्, खलेभुसम् इत्युक्ते कृषिसम्बन्धी वाक्यानि, कृषिसम्बन्धिनः शब्दाः। खलेभुसम् इत्युक्ते भवन्तः जानन्ति, क्षेत्रे कृषिः भवति, कृषि अनन्तरं धान्यं भवति, धान्यं कर्तनं कृत्वा गृहम् आनीय स्थापयन्ति। तर्हि इदानीं किं चलति इत्युक्ते एवं वदति, इदानीं खलेभुसम्। खलेभुसम् इत्युक्ते कर्तनं कृत्वा गृहम् आनीय स्थापितवन्तः इत्यर्थः। आयदिगवम् इत्यादि, तिष्ठद्भूः इत्यादि बहवः शब्दाः कृषिसम्बन्धी शब्दाः। भवन्तः कथयन्तु, एते शब्दाः के व्यवहारं कुर्युः? कृषिसम्बन्धी शब्दानां व्यवहारः के कुर्युः? कृषकाः कुर्युः। किं पण्डिताः कुर्युः वा? कृषकाः कुर्युः, सामान्यजनाः कुर्युः। एवं गार्हिकव्यवहारस्य वाणिज्यसम्बन्धी शब्दाः, एवम् अनेक शब्दाः सन्ति। एक शब्दः अस्ति शलाकापरि, एकपरि इत्यादि शब्दाः भवन्ति। तस्मिन् काले एक भाषायां धूर्ताः अपि प्रयोगं कृतवन्तः, तादृशशब्दाः सन्ति। द्यूतक्रीडां कुर्वन्ति, यद् भवन्तः जानन्ति खलु, द्यूतक्रीडा, धूर्ताः भवन्ति। तेषां मध्ये व्यवहारे ये शब्दाः आसन्, तेषां शब्दानां सङ्ग्रहः भट्टोजीदीक्षितेन कृतः। लघुसिद्धान्त, वैयाकरणसिद्धान्तकौमुद्यां वयं पठितुं। धूर्तानां मध्ये वा भवतु, कृषकाणां मध्ये वा भवतु, समाजस्य सर्वक्षेत्रेषु प्रयुक्तानां शब्दानाम् आवली दृश्यते। तर्हि तस्मादेव वयम् अवगन्तुं शक्नुमः, एषा भाषा सामान्यजनानां व्यवहारभाषा अस्ति। इदानीं जनाः कथयन्ति, एषा भाषा पण्डितानां भाषा, व्यवहारिकी भाषा न, जीवन्ती भाषा न, ग्रान्थिकी भाषा। एतादृशानां शब्दानां साधारणशब्दानां तत्र कः लाभः? एतत् प्रयोगे एव भवन्ति खलु, विना प्रयोगम् एते शब्दाः किं वदन्ति? तस्मात् एते बहुभ्यः अपरं वदामि, भवन्तः आश्चर्यम् अनुभवन्ति। इदानीं गच्छति इति शब्दः अस्ति खलु, गच्छति, गच्छति, गत्यर्थकः शब्दः तुबु इत्यर्थे गच्छति अस्ति। इतोपि गच्छति इत्यर्थे अपरः शब्दः कः? एकं शब्दम् इतोपि कथयतु।
गच्छति इति अर्थे अपरः शब्दः। याति, अटति, व्रजति, इतोपि चलति, चलति ग्रेट, इतोपि भ्रमति या किञ्चित् भ्रमति, ठीक है, भ्रमति भवति, सामान्य समाप्तम्। इतोपि महता प्रयत्नेन भवन्तः द्वित्रान् शब्दानपि कथयेयुः। यदि अहम् एकघण्टां यावत् भवता पुष् करोमि चेत्, इतोपि एकघण्टा पुष् करोमि चेत् महता प्रयत्नेन इतोपि एकः शब्दः भवति अथवा शब्दद्वयं भवति, समाप्तं। भवन्तः जानन्ति वा, मोर् देन् 80 रूट्स् आर् इन् संस्कृत टु मूव्। गत्यर्थः 80 धातवः, 80 उपरि धातवः सन्ति संस्कृतभाषायां। सो वेर् इस् द रिमैनिङ्ग् रूट्स्? वेर् आर् द रूट्स्? कुत्र गताः इति? यदि पञ्च भवन्तः उक्तवन्तः, पञ्चशब्दान् उक्तवन्तः अथवा षट् शब्दान् उक्तवन्तः, देन् वेर् इस् द 74? वेर् इस् द 70 रूट्स्? वयं न जानीमः एव। किमर्थम् इत्युक्ते व्यवहारेण प्रयोगः भवति चेदेव भवति। भवतः तमिळ् भाषायां गच्छति इत्यर्थे कति शब्दाः भवन्ति, भवन्तः ईसिलि तत् कथयितुं शक्नुवन्ति। तर्हि व्यवहाराभावेन एतादृशशब्दानां प्रयोगः न भवति। अपरन्तु व्याकरणलेखनसन्दर्भे एतत् सर्वम् एषा भाषा सरलभाषा, प्रायोगिकी भाषा इति अहं कथयितुम् इच्छामि। पतञ्जलि महाभाष्यं रचितवान्, पतञ्जलि महाभाष्यं रचितवान्। तर्हि शब्दानाम् अनुशासनम् इति महाभाष्यं। शब्दानाम् अनुशासनम्, अनुशासनम् इत्युक्ते असाधुशब्देभ्यः साधुशब्दान् विविच्य कथयति इति अनुशासनम्। असाधुशब्दाः अपि भवन्ति, साधुशब्दाः भवन्ति। के साधुशब्दाः, के असाधुशब्दाः इति करणम् अनुशासनम्। शब्दानाम् अनुशासनं महाभाष्यस्य कार्यम्। तर्हि पूर्वपक्षः पृच्छति, केषां शब्दानाम् अनुशासनं भवति? आचार्यः कथयति, वैदिकानां लौकिकानां च। उत्तरमस्ति वैदिकानां लौकिकानां च। तर्हि वैदिकशब्दाः इत्युक्ते वेदमन्त्रादिषु यद्वयं शक्नुमः। लौकिकशब्दाः व्यावहारिकशब्दाः लोके वयं वदामः। तर्हि यदि पतञ्जलिकाले यदि भाषायाः व्यवहारः तादृशः नास्ति, तर्हि किमर्थं लौकिकानां शब्दानाम् इति प्रयोगः? लोके भवम् इति लौकिकं, लोके भव इत्युक्ते मुखे भवम्। लौकिकशब्दः इत्युक्ते मुखे भवन्ति इति लौकिकः शब्दः, तर्हि तेषां शब्दानां प्रयोगः। यदि एषा भाषा व्यवहारे नास्ति, लोके नास्ति, मुखे नास्ति, तर्हि किमर्थं पतञ्जलि कथयति लौकिकानाम् इति? आसीत्, तत्र संशयः नास्ति। अनन्तरं तादृशशब्दाः अपि यथेष्टं सन्ति, तादृशशब्दाः बहवः सन्ति, परन्तु कालान्तरे प्रयोगाभावेन एतस्य न्यूनता जाता इति एवमस्ति। वयं सरलं संस्कृतं पाठयामः। अस्माकम् उपरि अपरः कश्चन आरोपः अपि अस्ति। एषा भाषा सिम्पल् अस्ति, नाट् सिम्प्लिफैड्। भवन्तः यदा संस्कृतभारती भाषायाः सिम्प्लिफिकेशन् करोति इति अस्ति, तथा नास्ति। सिम्पल् इति सिम्प्लिफैड् इति कथयति। इत्युक्ते किमपि सरलीकरणम्, अभूत तद्भावः इति वदति। पूर्वं सिम्पल् नास्ति, तद् बलेन सरलं करोति इति, तथा नास्ति। अहम् उक्तवान् भाषा सरला, व्याकरण पाणिनिव्याकरण आधारिता भाषा एव। दित्थः कीलालम् अश्नाति इत्यपि पाणिनीयव्याकरणं, बालः जलं पिबति इत्यपि पाणिनीयव्याकरणं। वयं किमपि सरलीकरणं न कृतवन्तः, सरलमेव अस्ति। परन्तु वयम् आरम्भस्तरे सरलं मुखं दर्शयामः इति अस्माकं महत्त्वं। तेन कारणेन जनाः आकृष्टाः भवन्ति। जनानां किं भवति, भवन्तः जानन्ति खलु, यदा अवरोधः स्टार्टिङ्ग् ट्रबल् भवति, पुरातनं बजाज् स्कूटर् इव, एते पीडितुं बजाज् स्कूटर् न दृष्टवन्तः। एते सर्वे एक्टिवा काले जीवन्ति। पुरातनकाले अस्माकं बाल्यकाले ज्येष्ठाः उपविशन्ति, ते जानन्ति। यदा बजाज् स्कूटर् भवति स्म,
बजाज स्कूटर सर्वदा एकवारमपि स्वयं स्टार्ट् न भवति, तदेकवारं चुकाना पड़ता है, तत् किञ्चिदेव पार्श्वे करोति, अहं तमिळ् भाषायां वक्तुं न जानामि, तर्हि तत् कृत्वा तदनन्तरं ठप् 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 इति किक् करोति चेत् पुनः स्टार्ट् भवति। स्टार्टिङ्ग् ट्रबल् इति साधारणं तस्य भाषायाः अपि एषः स्टार्टिङ्ग् ट्रबल् एव अस्ति अस्माकं, कारण प्रयोगाभावेन स्टार्टिङ्ग् ट्रबल्, प्रयोगः नास्ति चेत् स्टार्टिङ्ग् एकवारं स्टार्ट् भवति पुनः चिन्ता नास्ति। तर्हि सरलीकरणम् इति अस्माकं कार्यं न, वयं कदापि तादृशप्रयोगमपि न कुर्मः। अस्माकं भाषा इति सरलभाषा भवति, मानकभाषा भवति। अहम् अण्डर्लैन् करोमि, संस्कृतभारती यां भाषा प्रचारे आनयति, व्यवहारे आनयति, सा भाषा सरला अस्ति, मानकभाषा अस्ति। मानकभाषा इति स्टाण्डर्ड्, सिम्पल् स्टाण्डर्ड् संस्कृतम् इति अस्ति। वयं जनाः वदन्ति इदानीं आरम्भकाले इत्यादिकं वदामः, सिगरेट्टं पिबति इत्यादिकं वदति, स्कूलं गच्छामि इत्यादिकं, तथा न करणीयं, तथा प्रयोगः न करणीयः। यावश्शक्यं भाषा शुद्धा भवेत्, भाषा शुद्धया भाषया वक्तव्यं भवति। कारण संस्कृते सर्वेषामपि प्रयोगाणां, सर्वेषामपि व्यावहारिकभावानाम् आविष्काराय संस्कृतशब्दाः भवन्ति एव, तत्र संशयः नास्ति। तद् अस्माभिः अन्वेष्टव्यं, प्रयोगेण भवति तत्। सो अस्माकं भाषा सरलभाषा, व्यावहारिकी भाषा, तत्र संशयः नास्ति। अनन्तरम् एषा भाषा प्रयोगे आसीत् इत्यस्यापि अहं तद् भवतां पुरतः दर्शितवान्। एवं सहस्रशः उदाहरणानि दर्शयितुं वयं शक्नुमः, अर्थात् एतस्य भाषायाः व्यावहारिकत्वं दर्शयितुं। सो एतत् सरलमस्ति इति कारणेनैव समाजे एतस्याः भाषायाः प्रचारः सुसाध्यः अस्ति। एवमेतत् साध्यं न इति न, किञ्चित् बलेन, किञ्चित् प्रयत्नेन अस्माभिः तत् करणीयं भवति। साध्यमस्ति एतत्, साध्यमस्ति इत्यस्य उदाहरणानि इदानीं भवन्तः गत 40 वर्षेभ्यः, नियर् अबौट् 40 years, संस्कृतभारती एतत् कार्यं करोति। अहं भवन्तं वदामि, मम कालेज् अध्ययनकाले यदा अहम् 88 मध्ये MA कृतवान्, मम आचार्य 88 अस्ति, 88 मध्ये महाविद्यालये संस्कृतेन वार्ताकलापं करोति चेत् जनाः एतस्य उन्मादः इति कथयति स्म। उन्मादः इति गया तस्य क्रैक् अभूत् कथयति, किमर्थं? व्यवहारः नास्ति, व्यवहारः 88 तः वयम् इदानीम् आगत्य आफ्टर् 40 years वयं तिष्ठामः। भारते लक्षशः जनाः, लघुबालकादारभ्य वयोवृद्धपर्यन्तं गणः संस्कृतेन सम्भाषणं कर्तुं शक्नुवन्ति। एवमस्ति। तर्हि कथमेव परिवर्तनं जातम्? एतत् साध्यं। विश्वेपि एतादृश उदाहरणानि सन्ति। एतत् संस्कृतविषये न, भारतस्य विषये किञ्चित् अधिकः प्रयत्नः करणीयः। किमर्थम् इत्युक्ते अस्माकं लोकसङ्ख्या अधिका अस्ति। यदा वयं जानीमः विश्वे हीब्रू भाषायाः कथां वयं जानीमः। हीब्रू इति भाषा भवन्तः जानन्ति, इस्रायेल् इत्यत्र हीब्रू इति तेषां राष्ट्रभाषा। इस्रायेल् राष्ट्रमेव नासीत् पूर्वं। तत्सर्वं वस्तुतः सेकेण्ड् वर्ल्ड् वार् अनन्तरम् इस्रायेली जनता राज्यस्य जूताः सर्वे राष्ट्रस्य विश्वस्य भिन्नभिन्नभागं गतवन्तः। तेषां भाषा लुप्ता, यत्र यत्र ते गतवन्तः ते तत्रत्यां भाषाम् उक्तवन्तः, तत्रत्य भाषायाः आधारेण जीवनं कृतवन्तः। परन्तु 90s मध्ये, 19 शतके, 20th century मध्ये तेषां मनसि एका भावना उत्पन्ना, वयम् इस्रायेल् जनता विश्वस्य नानाभागेषु वयं निवसामः, तथा न करणीयम्, अस्माभिः तत्र गत्वा जीवितव्यम्। अस्माकं तेषां फादर् नेशन् इति सङ्कल्पः, अस्माकं पितृराष्ट्रं प्रति अस्माभिः गन्तव्यं। यदा वयं मातृभूमिः इति वदामः, तद्वत् पितृभूमिः इति कथयति। सो दे डिसैडेड् टु कम् टुगेदर्, तत्र इस्रायेल् मध्ये आगन्तुं ते प्रयत्नम् आरब्धवन्तः।
ते आगत्य भिन्नभिन्नराष्ट्रेभ्यः तत्र आगत्य भूमिं स्वीकृतवन्तः, निवासम् आरब्धवन्तः, कृषिं कर्तुम् आरब्धवन्तः। तदा तेषामेव चिन्तनम् अभवत्, अस्माकं काचित् भाषा भवेत्। अस्माकं पूर्वतनभाषा अस्ति, का भाषा? हीब्रू इति अस्माकं भाषा। हीब्रू इति भाषा, हीब्रू भाषा इति तेषां भाषा, तां भाषां वयम् आनयामः इति कश्चन प्रयत्नं कृतवान् बन् यहूदा इति कश्चन, सः तस्य प्रयत्नम् आरब्धवान्। तस्मिन् काले हीब्रू भाषया भाषणमिति पापः इव चिन्तयति स्म, परन्तु देवानां भाषा इति कथयति स्म। हीब्रू इति देवानां, द टङ्ग् आफ् प्रोफेट्स्, एवं पुस्तकमपि अस्ति। देवानां भाषा इति कथयति, देवभाषा इति मानवाः कथं कथयन्ति? संस्कृतस्य उपयोगः अपि अस्ति खलु, संस्कृतं देवभाषा। देवभाषा इति आदरः योग्यः, परन्तु देवभाषा इति दूरे स्थापयति चेत्, देवभाषा इति आदरेण सम्यक्, परन्तु अयम् आदरः भाषायाः तिरस्काराय भवति। सो दिस् इस् अ